पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्रीगुरुभ्यो नमः। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। श्लोक नंबर 71। विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। येषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति। ॐ तत्सत्। इति श्रीमद्भगवद्गीतोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। नमस्ते। अद्य वयं विधिलिङ्ग् कर्मणि भावे च प्रयोगे पठामः। विधिलिङ्ग् विषये वयं कर्तरि प्रयोगे वयं पठितवन्तः। इदानीं कर्मणि प्रयोगे अपि विधिलिङ्ग् तस्य कर्मणि प्रयोगे अनन्तरं भावे प्रयोगे अपि विधिलिङ्ग् प्रयोगविषये वयं ज्ञानं प्राप्नुमः। इदानीं यदा नियमः समानमेव वयं जानीमः एव। अत्र कर्मणि प्रयोगे कर्ता तृतीयविभक्तिमध्ये तिष्ठति, कर्म प्रथमाविभक्तिमध्ये भवति, अनन्तरं क्रियापदं कर्म अनुसृत्य रूपं स्वीकरोति वचने पुरुषे। अत्र तु लिङ्ग न भवति, वचने पुरुषे च। अनन्तरं क्रियापदनिर्माणं भवति। अत्र धातु स्वीकृत्य परे यकारः योजयामः, तदनन्तरं ते। पट् धातु भवति चेत् पठ्यते इति रूपं भवति। पठति कर्तरि मध्ये भवति, पठ्यते कर्मणि मध्ये भवति। धातुः सकर्मकः भवति चेत् तत्र कर्मणि प्रयोगः भवति, विधिलिङ्ग् अपि, विधिलिङ्ग् लकारे अपि। यदा धातुः अकर्मकः भवति तदा अत्र भावे प्रयोगः भवति। अत्र कर्मपदं न भवति, कारणम् अकर्मकः धातुः। अतः विधिलिङ्गे अपि समानमेव। अत्रापि कर्मपदं नास्ति इति कारणात् प्रथमाविभक्तिमध्ये किमपि पदं न भवति। अतः क्रियापदं डिफाल्ट् सेट्टिङ्ग् मध्ये गच्छति। अतः तद् डिफाल्ट् प्रथमपुरुषस्य एकवचनरूपं डिफाल्ट् भवति। अनन्तरं अत्र कर्ता तु तृतीयविभक्तिमध्ये एव भवति। स्पष्टं? यदा वयं विधिलिङ्ग् मध्ये प्रविशामः तदा अस्माकं बेस् इति वदति किल, आधारः लट् भवतु। प्रथमं वयं लट् रूपं स्मरामः, तस्मात्
विधिलिङ् इति परिवर्तनं कुर्मः चेत् बहु सुलभाय भवति। इदानीं पट् धातु तस्य लट् मध्ये किं भवति पठ्यते भवति पट् या ते पठ्यते इदानीं तस्य एव विधिलिङ् रूपम् आवश्यकं तदा किं करणीयं एकारस्य लेफ्ट् शिफ्ट् भवति अन्तिमे विद्यमान पठ्यते मध्ये अन्तिमे विद्यमान एकारस्य लेफ्ट् शिफ्ट् भवति अतः किं भवति पठ्येत भवति पठ्यते लट् पठ्येत विधिलिङ्ग् विधिलिङ्ग् संभावनार्थे अनन्तरं विद्यते च विधिलिङ्ग् इदानीं वयं पठ्यतेतः पठ्येत इति प्रथमपुरुषस्य एकवचनरूपं वयं प्राप्तवन्तः पठ्येत पठ्येयाथां पठ्येरन् पठ्येताः पठ्येयाथां पठ्येध्वं पठ्येय पठ्येवहि पठ्येमहि इति नवरूपाणि भवन्ति द्विवचने या श्रूयते पठ्येत पठ्येयातां द्विवचने प्रथमपुरुषे अनन्तरं पठ्येरन् सर्वदा अत्र प्रथमपुरुषे बहुवचने रन् क्रिकेट् स्मरतु रन् भवति पठ्येरन् अनन्तरं मध्यमपुरुषे पठ्येताः पठ्येयाथां द्वितीयथा अनन्तरं पठ्येध्वं पठ्येय पठ्येय पठ्येवहि पठ्येमहि इति रूपाणि भवन्ति इदानीं किञ्चित् रूपरटनं कृत्वा अग्रे गच्छामः चेत् सुलभाय भवति तदा एव वाक्यरचना सुलभं भवति कर्मणि प्रयोगः विधिलिङ्ग् रूपाणि संभावनार्थे विद्यर्थे सर्वे कृपया म्यूट् मध्ये गच्छन्तु पट् धातु तद् कर्तरि मध्ये विधिलिङ्ग् मध्ये किम् अस्ति पठेत् बालकः पठेत् अनन्तरं त्वं पठेः अहं पठेयम् इति रूपाणि भवन्ति विधिलिङ्ग् मध्ये अत्र कर्तरि प्रयोगे इदानीं कर्मणि प्रयोगे पठ्येत पठ्येयाथां पठ्येरन् पठ्येथाः पठ्येयाथां पठ्येध्वं पठ्येय पठ्येवहि पठ्येमहि अत्र प्रथमपुरुषे पठ्येत तदेव उत्तमपुरुषे पठ्येय तकारस्य स्थाने यकारः भवति किञ्चित् टेम्प्लेट् कथम् अस्ति इति वयम् एकवारं पश्यामः चेत् सुलभाय भवति अनन्तरं त्यज् धातु त्यजेत् त्यजेः त्यजेयं कर्तरि विधिलिङ्ग् इदानीं कर्मणि विधिलिङ्ग् त्यज्येत त्यज्येयाथां त्यज्येरन् त्यज्येताः त्यज्येयाथां त्यज्येत्वं त्यज्येय त्यज्येवहि त्यज्येमहि ज्ञा धातु जानीयात् जानीयाः जानीयां कर्तरि प्रयोगे कर्मणि प्रयोगे ज्ञायेत ज्ञायेयाथां ज्ञायेरन् ज्ञायेथाः ज्ञायेयाथां ज्ञायेध्वं ज्ञायेय ज्ञायेवहि ज्ञायेमहि अनन्तरं दृश् दृश् धातु विधिलिङ्ग् कर्तरि प्रयोगे पश्येत् पश्येः पश्येयं कर्मणि प्रयोगे दृश्येत दृश्येयाथां दृश्येरन् दृश्येताः दृश्येयाथां दृश्येध्वं दृश्येय दृश्येवहि दृश्येमहि अत्र पश्यामः चेत् समान टेम्प्लेट् अधिकभेदः न दृश्यते धातु करोति तद् कुर्यात्
कुर्याः कुर्यां क्रियेत क्रियेयातां क्रियेरन् क्रियेथाः क्रियेयातां क्रियेध्वं क्रियेय क्रियेवहि क्रियेमहि अंगी योजयामः चेत् तानं गच्छति अत्र अंगीकुर्यात् अंगीकुर्याः अंगीकुर्याम् अत्र अंगीक्रियेत अंगीक्रियेयाताम् अंगीक्रियेरन् अंगीक्रियेथाः अंगीक्रियेयाथाम् अंगीक्रियेध्वम् अंगीक्रियेय अंगीक्रियेवहि अंगीक्रियेमहि इति गच्छति दा धातु सर्वं वयं न पठामः केचन किञ्चित् अभ्यासार्थम् अहं पूर्वमेव प्रेषितवान् भवन्तः पठन्तु अनन्तरं प्रतिदिनं गृहे किञ्चित् पठन्तु तदा अभ्यासः भवति दा धातु दद्यात् दद्याः दद्यां कर्तरि मध्ये विधिलिङ्गे इदानीं दीयेत दीयेयातां दीयेरन् दीयेथाः दीयेयाथां दीयेध्वं दीयेय दीयेवहि दीयेमहि इति कर्मणि प्रयोगे रूपाणि भवन्ति कर्मणि प्रयोगे विधिलिङ्गे तत्र नवरूपाणि भवन्ति इदानीं भावे प्रयोगविषये किञ्चित् पश्यामः भावे प्रयोगे एकमेव क्रियापदं भवति तद् डिफाल्ट् तद् प्रथमपुरुष एकवचनमेव इदानीं भू धातु स्वीकुर्मः चेत् अत्र कर्तरि मध्ये विधिलिङ्गे भवेत् भवेये भवेयं पुनः एकैकस्य एकवचनं द्विवचनं बहुवचनं भवति वयं पठितवन्तः एव इदानीं यदा भावे प्रयोगे वयं प्रविशामः चेत् अत्र भावे प्रयोगे केवलम् एकरूपमेव भवति तद् भूयेत भूयेत एव अनन्तरं तत्र द्विवचनं बहुवचनम् अनन्तरम् उत्तमपुरुषः मध्यमपुरुषः इति रूपाणि न भवन्ति डिफाल्ट् प्रथमपुरुष एकवचनम् अनन्तरं जन् जायेत जायेथाः जायेय अत्र भावे प्रयोगे जायेत शक् शक्नुयात् शक्नुयाः शक्नुयाम् इति कर्तरि प्रयोगे अत्र भावे प्रयोगे शक्येत अत्र पुनः उपरि दोषः अस्ति कर्मणि इति टैप् कापी पेस्ट् कारणात् सर्वं भवति अत्र भावे इति लेखनीयम् अहं करोमि अनन्तरं मास् अन्य किमपि एकं स्वीकुर्मः वा पतत् पतेत् पतेः पतेयं भावे प्रयोगे पत्येत अनन्तरं स्था धातु तिष्ठेत् तिष्ठेः तिष्ठेयं कर्तरि प्रयोगे विधिलिङ्गे यानी कर्मणि प्रयोगे भावे प्रयोगे केन कारणेन भावे प्रयोगे सा अकर्मकः अतः सीयेत इति एकरूपमेव भवति अस्तु इदानीं वयं पुस्तकं स्वीकुर्मः महोदय वदतु भगिनि अत्र भावे प्रयोगे जन् धातुः अस्ति किल तस्य विधिलिङ् कर्तरि विधिलिङ् कर्मणि रूपं द्वयमपि समानरूपं वा यदा दिवादिगणे भवति तदा समानरूपं भवति कारणं दिवादिगणे यकारः अस्ति पूर्वमेव कर्तरि मध्येपि यकारः अस्ति अतः कर्मणि मध्ये पुनः यकारः न योजनीयः अतः समानरूपं भवति अस्तु धन्यवादः महोदय स्पष्टम् अस्तु महोदय धन्यवादः इदानीं वयं पुस्तकं स्वीकुर्मः 22तमे पाठे विधिलिङ्गे कर्मणि भावे च विषये पाठः अस्ति वयं आरम्भे अभ्यासं कृत्वा अन्य विषयान् दृष्ट्वा पाठं पठामः इदानीं वयं पुटसंख्या 148 स्वीकरोतु अत्र दृश् धातोः वयं
पठितवन्तः एव तथापि पुस्तके अस्ति इति कारणात् वयम् एकवारं तद् पठामः। दृश्य धातुः तद् कर्तरि मध्ये पश्येत् विधिलिङ्ग। इदानीम् अत्र कर्मणि मध्ये दृश्येत दृश्येयातां दृश्येरन् दृश्येताः दृश्येयातां दृश्येद्वं दृश्येय दृश्येवहि दृश्येमहि इति रूपाणि भवन्ति। अत्र पुटसंख्या 147 तत्र एतानि वाक्यानि सावधानतया परिशीलयत। भवन्तः सर्वे म्यूट् मध्ये भवन्तु, अहं पठामि, यत्र आवश्यकता अस्ति तत्र अहं वदामि, अनन्तरं समयः अस्ति तदा किमपि सन्देहः अस्ति चेत् पृच्छन्तु, अहं पठामि इदानीं। क्षत्रियः युद्धं कुर्यात् आरम्भे कर्तरि प्रयोगे वाक्यं दत्तमस्ति, तस्य एव कर्मणि प्रयोगे परिवर्तनमपि कृतमस्ति। क्षत्रियेण युद्धं क्रियेत सर्वं विधिलिङ्ग पाठः। पंडिताः गतासून् अगतासून् च न अनुशोचेयुः। गतासु प्राणः, प्राणः अथवा प्राणाः, प्राण बहुवचने वदन्ति, प्राणाः गताः, प्राणाः न गताः। अतः एव गतासून् गतासुः उकारान्त इति कारणात् गुरुः गुरून् गतासुः गतासून् बहुवचने, न आगतासुः आगतासून्। पंडितैः गतासवः, इदानीं पश्यतु, गुरुः गुरु गुरवः, प्रथमाविभक्ति मध्ये गुरवः भवति, तदेव अत्र गतासवः प्रथमाविभक्ति बहुवचने, तदेव द्वितीयाविभक्ति बहुवचने गतासून् भवति, गुरुं गुरु गुरून्। पंडितैः गतासवः अगतासवः च न अनुशोच्येरन्। शोकं न भवतु इति भगवान् कृष्णः वदति। सर्वेपि स्वधर्मम् आचरेयुः, सर्वैः अपि स्वधर्मः आचर्येत। सैनिकः शत्रून् जयेत्, सैनिकेन शत्रवः जीयेरन्। अत्र बहुवचनम्, अत्र सैनिकः शत्रून् जयेत् एकवचनवाक्यम्, अत्र तदेव यदा परिवर्तनं भवति तदा सैनिकेन शत्रवः जीयेरन् इदानीं बहुवचनवाक्यं जातं। कारणम् अत्र कर्मपदं बहुवचने अस्ति इति कारणात् क्रियापदमपि बहुवचने भवति, जीयेरन्। सारथयः रथान् चालयेयुः, तद् बहुवचनवाक्यम्। इदानीं सारथिभिः रथाः चाल्येरन्। भवान् ज्ञानं विन्देत्, विन्द लाभे, विद् धातु, भवान् ज्ञानं विन्देत्। भवता ज्ञानं विन्द्येत इति अत्र मम पुस्तके दत्तमस्ति। द्वितीयपुस्तके अपि तादृशमेव अस्ति वा? विन्द्येत इति दत्तमस्ति वा? कोऽपि वदति वा? आं महोदय। अस्तु, इदानीं सर्वे कृपया म्यूट् मध्ये गच्छन्तु। विन्द्येत इति क्रियापदं यदा अहम् अन्वेषणं कृतवान् सर्वत्र तादृशं क्रियापदमेव नास्ति इति वदति। अनन्तरम् अत्र अन्य कार्यं किम् इत्युक्ते, कथं वयं रचयामः? धातु विद्येव, लाभे अपि विद्येव, अनन्तरं सत्तायामपि विद्येव, अतः विद् धातु, अनन्तरं यकारः ते विद्यते एव भवति, अथवा विद्येत इति एव रूपं भवति। किन्तु अत्र किमर्थं नकारः मध्ये अस्ति अहं न जाने, अतः अहं पठामि, भवता ज्ञानं विद्येत। आत्मना आत्मानम् उद्धरेत्, आत्मना आत्मा उद्रियेत।
योगी आत्मानं युञ्जीत युज् धातु योगी आत्मानं युञ्जीत कुत्र योजयति अत्र परमात्मा अस्ति किल अथवा अन्य किमपि अन्तर्यामि तत्र योजयतु इति महोदय अत्र यद्यपि युञ्जीत इति अस्ति भवतः PDF मध्ये युज्येत इत्येव अस्ति इति अहं स्मरामि ह्यः दृष्टवती अतः किमर्थं भेदः इति न अवगतं महोदय युज्येत इत्येव भवतः PDF मध्ये अस्ति महोदय अहं वदामि युञ्जीत तद् कर्तरि युञ्ज्यात् तदपि कर्तरि किन्तु युज्येत कर्मणि अत्र उभयपदी इति कारणात् रूपद्वयं मिलति कर्तरि मध्ये युञ्जीत तन्निमित्तमेव अत्र वाक्य द्वयं दत्तमस्ति युञ्जीत युञ्ज्यात् इति द्वयं दत्तमस्ति कारणं कर्तरि प्रयोगे उभयपदी इति कारणात् रूपद्वयं मिलति एव एक कर्तरि रूपं मिलति एक परस्मैपदी रूपं मिलति अनन्तरम् आत्मनेपदी रूपं मिलति अत्र विधिलिङ्गे अपि किन्तु अत्र कर्मणि प्रयोगे एकमेव सर्वम् आत्मनेपदी रूपमेव अतः युज्येत युञ्ज एव दत्तमस्ति युञ्ज एव युञ्जीत कर्तरि प्रयोगे विधिलिङ्गे अनन्तरं युञ्ज्यात् तदपि शुद्धं युञ्ज्यात् तद् परस्मैपदी विधिलिङ्गे युञ्ज्यात् इति दत्तमस्ति कर्तरि प्रयोगे कर्मणि प्रयोगे युज्येत इति भवतः PDF मध्ये दत्तमस्ति शुद्धम् अत्र किमपि दोषः नास्ति अस्तु महोदय महोदय तस्य धातुः कः युज् युज् धातुः युज् युनक्ति अत्र पुस्तके एव दत्तमस्ति युञ्जीत दत्तमस्ति किल अष्टमवाक्यं योगी आत्मानं युञ्जीत शुद्धं वाक्यं कर्तरि प्रयोगे युञ्जीत अत्र विधिलिङ्ग लकारे अस्ति अनन्तरं योगी आत्मविशुद्धये योगं युञ्ज्यात् तदपि पुस्तके दत्तमस्ति तद् युञ्ज्यात् अपि विधिलिङ्गे युज् एव धातु युञ्जीत अपि विधिलिङ्गे युज् एव धातु इदानीं रूपद्वयं मिलति इति कारणात् एकरूपं शुद्धम् अन्यरूपम् अशुद्धं वा इति भ्रमणं न भवेत् अत्र एकरूपम् आत्मनेपदिरूपम् अन्येकरूपं परस्मैपदिरूपं केन कारणं किं युज् धातु उपयभति किन्तु अत्र यदा कर्मणि प्रयोगे वयम् आगच्छामः धातुः उपयपदी भवतु अथवा केवलं परस्मैपदी भवतु अथवा आत्मनेपदी भवतु अत्र कर्मणि प्रयोगे एकमेव रूपं भवति तद् आत्मनेपदी रूपं स्पष्टं सर्वः गीतां पठेत् सर्वेण गीता पठ्येत योगी आत्मानं आत्मनि पश्येत् योगिना आत्मा आत्मनि दृश्येत अत्र वाक्यानि सुलभानि एव अत्र किं भवति इत्युक्ते कर्तृपदं तृतीयाविभक्ति मध्ये परिवर्तनं भवति अनन्तरं कर्मपदं प्रथमाविभक्ति मध्ये भवति क्रियापदं भिन्नं भवति भवन्तः सर्वे अपि अर्पणभावेन कुर्युः भवद्भिः सर्वमपि अर्पणभावेन क्रियेत भक्तः भगवती बुद्धिं निवेशयेत् भक्तेन भगवती बुद्धिः निवेश्येत सर्वः कामादित्रयं त्यजेत् सर्वेण कामादित्रयं त्यज्येत अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु आचार्य अत्र भक्तः भगवती बुद्धिं निवेशयेत् अर्थं किम्
भगवती न ईश्वरे तद् सप्तमी एकवचनं भगवत् शब्दस्य अस्तु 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 भक्तः ईश्वरे बुद्धिं निवेशयेत् निवेशयेत् इत्युक्ते प्रवेशं करोतु तत्र बुद्धिः अत्र यत्र सिनेमा मध्ये न गच्छेत् अस्तु आचार्य संस्कृतं मध्ये गच्छेत् ईश्वरस्य अत्र भगवती इति अत्र ईश्वरस्य विषये अस्माकं मनः अथवा भक्तस्य मनः अथवा बुद्धिः तत्र तिष्ठेत् तत्र प्रवेशं कुर्यात् अन्यत्र प्रवेशं करोति चेत् अस्माकं जीवनं नष्टं भवति कर्तरिप्रयोगः इदानीं भावे प्रयोगः भावे प्रयोगः इत्युक्ते धातुः अकर्मकः वयं सुखी यदा अकर्मकः इति वदामः सर्वदा अकर्मकः भवति वा अत्र औपदेशिक धातु अकर्मकः इत्युक्ते अकर्मकः भवति तत्र किमपि टिङ्करिङ्ग् कुर्मः चेत् तत्र किमपि उपसर्गं योजयामः चेत् अथवा अन्यरीत्या तस्य परिवर्तनं कुर्मः चेत् तदापि तद् अकर्मक अकर्म तिष्ठति वा इत्युक्ते न अतः यदा कारणं किं यदा वयम् उपसर्गं योजयामः तदा त्रिविध कार्याणि भवन्ति एकः तु पोषणार्थे समानार्थे तिष्ठति अन्य तु विरोधार्थे भवति अन्य तु नूतनार्थम् आनयति एतत् सर्वं वयं दृष्टवन्तः एव उपसर्गयोजनेन पूर्णतया अर्थपरिवर्तनं भवति अतः यदा अर्थपरिवर्तनं भवति तदा नूतन अर्थः इति कारणात् तत्र सकर्मक अकर्मक धातुः सकर्मक भवितुम् अर्हति एव अतः यदा उपसर्गयोजनेन पूर्वं यः धातुः सकर्मकः अथवा अकर्मकः आसीत् तद् उपसर्गयोजनात् परमपि सकर्मकः अकर्मकः इति वयं वक्तुं न शक्नुमः अस्माभिः द्रष्टव्यं सेन्स् द्रष्टव्यं यदा वयं सेन्स् पश्यामः अर्थं पश्यामः तदा एव वयम् अवगच्छामः अत्र सकर्मकः भवति अकर्मकः भवति इति अस्तु उदाहरणार्थं विश्व विश्व धातु सकर्मकः प्रविशति प्रापि सकर्मकः प्रविशति गृहं प्रविशति मन्दिरं प्रविशति किन्तु तद् विश्व उप इति उपसर्गं स्वीकरोति उपविशति उपविशति अकर्मकः भवति उप इति एक उपसर्ग योजनेन उपविशति इति भवति अत्र अकर्मकः किन्तु विश्व धातु विशति सकर्मकः स्पष्टम् अस्तु महोदय निवेशयति तत्रापि विश् इत्येव धातु नि उपसर्गसहितं वा कुत्र निवेशयति इति वयं क्रियापदम् आम् आम् नि उपसर्ग विश्व तत्र गुणप्राप्ति भूत्वा निवेशयति पुनः तत्र निच् मध्ये अस्ति वा इति द्रष्टव्यं भगिनी यद् अनिच् रूपं वा निच् रूपं वा एकविषयः तु उपसर्गः अन्येकविषयः निच् अनिच् मध्ये एतद् अकर्मकः यदा निच् मध्ये सकर्मकः भवितुम् अर्हति अस्तु महोदय यदा धातोः टिङ्करिङ्ग् कुर्मः तदा अन्येषामपि टिङ्करिङ्ग् भवति एव एतत् सर्वं वयं स्मरामः स्मरणीयम् एतत् सर्वम् अस्माभिः स्मरणीयं न न भाषा स्मरणेन भाषा न भवति श्रुत्वा श्रुत्वा भाषणं करोतु अत्रापि तादृशमेव पठित्वा पुनः पुनः पठतु पुनः पुनः शृणोतु पुनः पुनः वदतु तावदेव सर्वं इदानीम् अष्टाध्यायी पठित्वा तदनन्तरं अहं भाषणं करोमि इति अस्मिन् जन्मनि न भवति अस्तु महोदय अस्तु वयं सुखिनः स्याम अस्माभिः सुखिभिः भूयेत अत्र स्याम अस् धातु डिफेक्टिव् तस्य रूपं नास्ति अत्र कर्मणि भावे प्रयोगे अतः भू धातु भूयेत भवति योगी मत्परः आसीत आसीत अत्र कर्तरि प्रयोग विधिलिङ्ग अत्र धातु आस् आस्ते आसनम् आस् उपवेशनं योगिना
मत्परेण आस्येत अत्र आस् तस्य पूर्ण धातुः तत्र सर्वलकारेषु रूपाणि मिलन्ति अतः आस्यते आस्येत साधकः बुद्ध्या शनैः इन्द्रियेभ्यः उपरमेत् उपरम रम रमेत् उपरमेत् इति सेसेशन् न करोति इत्यर्थे बहिः तिष्ठति त्यजति अर्थे उप यदा उप इति उपसर्गं योजयामः तत्र अर्थः भिन्नः भवति विपरीत अर्थे भवति उपरमेत् इति अत्र तस्य मनः न गच्छति इत्यर्थे साधकेन बुद्ध्या शनैः इन्द्रियेभ्यः उपरम्येत रम्येव अथवा रम्यते रम्येत उपरम्येत पंडितः समदर्शी भवेत् पंडितेन समदर्शिना भूयेत भवेत् भूयेत समदर्शी नकारान्त प्रातिपदिकं समदर्शिन् समदर्शी अतः समदर्शिना इति भवति महोदय अत्र एव समदर्शना इति तदपि किमर्थं तृतीय विभक्तिं रूपं स्वीकरोति इत्येव न अवगतं विशेषण भावम् इति रूपे इति कारणेन भवति वा अत्र आम् पंडितः समदर्शी अत्र विशेष विशेष भावः अस्ति किल कीदृशः पंडितः समदर्शी पंडितः अस्तु महोदय अस्तु अस्तु अतः द्वयोः अपि अत्र यदस्ति विशेष विशेष भावः अस्ति इति कारणात् द्वयोः अपि तृतीया विभक्ति कोऽपि अशुचौ नरके न पतेत् केनापि अशुचौ नरके न पत्येत अत्र अशुचौ सप्तमी सप्तमी मध्ये पदमस्ति चेत् अस्माभिः किमपि न करणीयं नरके सर्वं समानं तत्रैव तिष्ठति पूर्वतनपाठेषु कर्मणि प्रयोगस्य भावे प्रयोगस्य च नियमाः उक्ताः ते एव नियमाः अत्रापि अन्विताः भवन्ति यत् वयं दृष्टवन्तः तदेव पूर्वं यत् उक्तं तदेव नियमाः अत्र भवन्ति पुनः अभ्यासः अवशिष्टरूपाणि रिक्तस्थानेषु पूरयत वद् धातुः वदेत् अत्र सम्प्रसारणं भवति विधिलिङ्गे कर्मणि प्रयोगे अत्र विधिलिङ्ग् मध्ये उद्येत कोऽपि वदति वा इदानीम् उद्येत पुनः कोऽपि वदतु अथवा अहं वदामि महोदय अहं प्रयत्नं करोमि महोदय उद्येत उद्येयाताम् उद्येरन् उद्येताः उद्येयाताम् उद्येध्वम् उद्येय उद्येवहि उद्येमहि भवतु इदानीं नी धातु नयेत् कत्तरि मध्ये नीयेत इदानीं कर्मणि विधिलिङ्गे पूरयति वा अहं वदामि महोदय नीयेत नीयेयातां नीयेरन् नीयेताः नीयेयातां नीयेध्वं नीयेय नीयेवहि नीयेमहि अस्तु आह्वे आह्वयेत् आहूयेत इदानीं पूरयति वा कोऽपि आहूयेत आहूयेयाताम् आहूयेरन् आहूयेथाः आहूयेयाथाम् आहूयेरध्वम् आहूयेध्वम् आहूयेध्वम् आहूयेय आहूयावहि आहूयामहि आहूयेवहि आहूयेमहि ये आहूयेवहि पुनः वदति वा आहूयेत आहूयेयाताम् आहूयेरन् आहूयेथाः आहूयेयाथाम् आहूयेध्वम् आहूयेय आहूयेवहि आहूयेमहि बहु उत्तमम् एतानि वाक्यानि कर्मणि परिवर्तयत अत्र वाक्यानि कर्तरि प्रयोगे दत्तानि अस्माभिः किं करणीयम् अत्र कर्मणि मध्ये वा भावे मध्ये वा परिवर्तनं करणीयम् अत्र कर्मणि दत्तमस्ति कर्मणि इति अहं चिन्तयामि नास्तु भवन्तः श्लोकान् पठेयुः भवद्भिः श्लोकाः पठ्येरन्
बहु उत्तमं। मित्राणि ग्रन्थान् दद्युः। मित्राणि ग्रन्थाः दियेरन्। अशुद्धम्। अन्य एका भगिनी वदतु। एका भगिनी अशुद्धम् उक्तं चेत् तत्र स्थगतं भवतु, अन्य कोऽपि शुद्धीकरोतु। एका भगिनी वदति वा इदानीं? मित्रैः ग्रन्थाः दीयेरन्। शुद्धम्, उत्तमम्। अनन्तरं वयं कीर्तिं विन्देम। अस्माभिः कीर्तिः विन्द्येत। तद् विन्द्येत तत् पुस्तके दत्तम् अहं न जाने, किन्तु विद्येत शुद्धम् इति मम अभिप्रायः। अस्तु। पुरुषाः कर्माणि कुर्युः। पुरुषैः कर्माणि क्रियेरन्। पुनः वदतु। पुरुषैः कर्माणि क्रियेरन्। उत्तमं। भवन्तः इन्द्रियाणि निगृह्णीयुः। अत्र ग्रह् धातु। भवद्भिः इन्द्रियाणि निगृह्येरन्। पुनः वदति वा? भवद्भिः इन्द्रियाणि निगृह्येरन्। बहु उत्तमम्, उत्तमम्। अनन्तरं भवन्तः काम्यानां कर्मणां न्यासं जानीयुः। अत्र मम पुस्तके न्यासमपि दत्तमस्ति, सन्न्यासमपि दत्तमस्ति। अन्य पुस्तके अपि तादृशमस्ति वा, अथवा एकं कट् कृतं वा? मम पुस्तके तादृशम् अस्ति आचार्य। तथास्तु, तथे समानमेव अस्ति। भवन्तः काम्यानां कर्मणां न्यासं सन्न्यासं जानीयुः इति दत्तमस्ति। तद् तादृशं भवितुं चेत् तत् च आवश्यकं भवति। अनन्तरम् इदानीम् एकं वयं कुर्मः, सन्न्यासं निष्कासयतु, केवलं न्यासं स्वीकरोतु। कृत्वा कोऽपि वदतु। इदानीं भवन्तः काम्यानां कर्माणां न्यासं जानीयुः। अनन्तरम् अन्यवाक्यं भवितुमर्हति, भवन्तः काम्यानां कर्माणां सन्न्यासं जानीयुः इति द्वितीयवाक्यं भवति चेत् अस्माकं स्तरे सम्यक् भवति। अत्रापि न्यासं सन्न्यासम् इति चेत् तत्र आवली भवति, पुनः च त्यक्तमस्ति। अतः वयम् एकं स्वीकुर्मः चेत् पर्याप्तम्। इदानीं भवन्तः काम्यानां कर्माणां न्यासं जानीयुः परिवर्तनं करोतु। भवद्भिः काम्यानां कर्माणां न्यासः न्यायेत्। न्यायते न्यायत वा? न्यायेत्। अशुद्धम्। अन्य कोऽपि वदति? भवद्भिः काम्यानां कर्माणां न्यासः न्यायेत। न्यायेत शुद्धं। कोऽपि यज्ञदान तपः कर्म न त्यजेत्। कोऽपि वदति वा? केनापि यज्ञदान तपः कर्म न त्यजेत्। अत्र यज्ञदान तपः कर्म इति पृथक् पृथक् पदद्वयं नास्ति। यज्ञदान तपः कर्म एक समस्तपदम्। अतः तादृशं भवती वदतु। केनापि यज्ञदानतपः कर्म न त्यजेत। उत्तमं। कारणं यज्ञदानतपःकर्म नपुंसकलिङ्गपदम्, अतः प्रथमाविभक्ति अनन्तरं द्वितीयाविभक्ति मध्ये समानरूपं स्वीकरोति। अस्तु, एतानि वाक्यानि भावे परिवर्तयथ। अत्र किमपि सन्देहः अस्ति वा? महोदय, अत्र निगृहीयुः तस्य कर्मणि रूपं निग्रह्येत् वा? एकनिमिषं वदामि। ग्रह् धातु तद् क्रयादिगणे अस्ति, तदपि उभयपदी। गृह्णाति गृह्णीते इति लटि रूपद्वयं भवति। लट् मध्ये गृह्णाति गृह्णीते यदा विधिलिङ्ग भवति तत्र पुनः एक गुणप्राप्ति भवति। अतः गृह्णीयात् गृह्णीत
इति विधिलिङ्गे कर्तरी प्रयोगे। इदानीं यदा कर्मणि मध्ये परिवर्तनं कुर्मः धातुतो ग्रह्, तद् कर्मणि मध्ये गृह्यते इति रूपं स्वीकरोति। अत्र ग्रह् तस्य सम्प्रसारणं ऋकारः रेपस्य, अतः गृह्यते। कर्मणि मध्ये गृह्येत, गृह्यते, गृह्येत, शुद्धं वा? गृह्येत विधिलिङ्ग् मध्ये भवति। गृह्यते अत्र कर्मणि लट् गृह्यते, कर्मणि विधिलिङ्ग् गृह्येत। स्पष्टम्? अत्र उभयपदी इति कारणात् अत्र कर्तरी प्रयोगे रूपद्वयं भवति। अस्तु, इदानीम् अग्रे गच्छामः वा? अन्य किमपि सन्देहः अस्ति वा? महोदयेन अष्टमवाक्ये केऽपि कर्मणः फलं न काङ्क्षेयुः इति अस्ति। पुस्तके तस्य उत्तरं केन अपि इति अस्ति। कैः अपि इति शुद्धं किल? के अपि, के बहुवचनं, कैः अपि शुद्धं। अतः बहुवचने अत्र तस्य परिवर्तनं करणीयं चेत् कैः अपि उत्तमम्। अस्तु महोदय। कैः अपि कर्मणः फलं काङ्क्षेत। अस्तु, अन्य किमपि सन्देहः अस्ति वा? अस्तु, अग्रे गच्छामः। एतानि वाक्यानि भावे परिवर्तयत। इदानीं पुनः कर्तरी वाक्यानि, तस्य परिवर्तनं भावे। भावे इति उक्तम् इति कारणात् वयं जानीमः क्रियापदम् अथवा धातुः अकर्मकः इति। भवान् तिष्ठेत्, एतत् बहु सुलभं भवति। भवान् तिष्ठेत्, भवान् तिष्ठेत्। भवता स्थीयेत, स्थीयेत। पूर्णवाक्यं वदतु। भवता स्थीयेत। शुद्धं। जनाः मोदेरन्। जनैः मुद्येत। उत्तमं, जनैः मुद्येत। सूर्यः प्रकाशेत। सूर्येण प्रकाशयेत। सूर्येण प्रकाशयेत। मित्रम् उपविशेत्। मित्रेण उपविश्येत। मित्रेण उपविश्येत। दीपः ज्वलेत्। दीपेन ज्वल्येत। पूर्णवाक्यं पुनः वदतु। दीपेन ज्वल्येत। उत्तमं। भगवद्गीता विलसेत्। भगवद्गीतया विलस्येत। उत्तमं, भगवद्गीतया विलस्येत। अहम् अधर्मे न रमेय। मया न रम्येत। तदेव वा? अन्य कोऽपि वदति वा? मया अधर्मे न रम्येत। मया अधर्मे न रम्येत। मया अधर्मे न रम्येत। उत्तमम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति। आचार्य, विलसेत् इत्युक्ते किम्? लस्, लस् इस् लस्टर्। अस्तु अस्तु। लूमिनस् लस्टर्, लस् वि समानार्थे। विलसेत् तस्य प्रकाशः भवतु, सर्वत्र प्रचारः भवतु इति अर्थे। अस्तु आचार्य। अत्र किमपि सन्देहः नास्ति चेत् अग्रे गच्छामः। सूक्तिः परान् समुपसेवेत न सेव्येत परम्परैः। अत्र एकवाक्यम् अस्ति कर्तरी प्रयोगे। सर्वे कृपया म्यूट् मध्ये गच्छन्तु। एकवाक्यम् अस्ति अत्र कर्तरी प्रयोगे, परान् समुपसेवेत। कर्तरी
अनन्तरम् एक कर्मणि वाक्यमस्ति परं परैः न सेव्येत अर्थः कः अन्येषां कृते अस्माभिः सेवा करणीया सर्वैः केवलम् एकैक सर्वान् वयं प्रेरयामः अन्येषां कृते सहायं करोतु इति किन्तु स्वस्य सहायं करोतु इति वयं न प्रेरयामः अस्माकं कार्यं वयमेव कुर्मः अस्माकं सेवनार्थम् अन्येषां प्रेरणा अथवा कष्टं न दद्मः किन्तु यत्र आवश्यकम् अस्ति साहाय्यम् अत्र सेवनं वयं जानीमः सेवनं यत्र आवश्यकम् अस्ति इदानीं कोरोना काले सर्वेषाम् एतद् आवश्यकता अस्ति तत्र वयं सर्वे वयं सेवां कुर्मः किन्तु सर्वे मम सेवां कुर्युः अहं किमपि करोमि अहं पालनं न करोमि अहं मुखकवचं न धरामि अहं हस्तप्रक्षालनं न करोमि किन्तु यदा मम रोगः भवति तदा सर्वे मां स्वीकुर्वन्तु अनन्तरम् उत्तम एक हास्पिटल् मध्ये मम कृते एक व्यक्तिगत एक नर्स् एक डाक्टर् सर्वे मम सेवनं कुर्वन्तु इति न भवतु इति एक अर्थः अत्र अन्य एक अर्थः अपि अस्ति तद् यावत् पर्यन्तं वयम् अन्येषां सहायं कर्तुं न सिद्धाः अथवा न कृतवन्तः तदा अस्माकं सेवनं कर्तुम् अन्येषाम् एक अपेक्षा अयोग्या अहं सेवां न करोमि किन्तु मम सेवा अन्यः करोति इति भावः अयोग्यविषयः इति अपि अत्र सूक्तेः अर्थः भवति स्पष्टम् एतत् परस्परं भवितव्यम् अहमपि सेवां करोमि अन्यजनाः अपि मम सेवां कुर्युः यदा मम आपत् भवति मम कष्टकालं भवति तदा अहं किमपि न करोमि किन्तु सर्वे मम कार्यं कुर्वन्तु मम सेवनं कुर्वन्तु तादृशभावः न युक्तः न उचितभावः इदानीं समाप्तः 22 पाठः अस्माभिः साहाय्यं क्रियेत कर्मणि भावे प्रयोगः लिङ् लकारे अत्र एक लघु सम्भाषणं भवति एतत् सम्भाषणम् उच्चैः पठत गणेशः अयि भोः अत्र सन्ति वा भवन्तः बहुकालात् आरभ्य अन्विष्यामि भवद्भिः अत्र भूयेत इति न ऊहितुं मया अत्र दिल्ली मध्ये मित्रद्वयम् इदानीं मिलति एकः वदति भवान् अत्र दिल्ली मध्ये अस्ति वा अहं न जानामि अरे ऊहमपि न कृतवान् भवान् तु चेन्नै मध्ये अस्ति इति अहं चिन्तयामि तादृशं भवति अहो गणेश कदा देहलीम् आगतः भवान् अद्य प्रातः एव गणेश किमर्थम् अस्मान् अन्विष्यति माला पृच्छति सः पूर्वम् उक्तवान् किल अहम् अन्वेषणं कुर्वन् आसम् इति अस्तु मया गणेश किमर्थम् अस्मान् अन्विष्यति मया कथं वा ज्ञायेत अहं कथं जानामि तमेव पृच्छतु गणेश भवान् किमर्थम् अस्मान् अन्विष्टवान् भवद्भिः ज्ञायेत एव अमितस्य पितुः अपघातः जातः इति अमितः इति मित्रं द्वयोः तस्य पितुः अपघातः इति एक्सिडेंट अपघातः जातः इति आम् के एव तत् ज्ञातं तदर्थमेव वयम् अत्र सम्मिलिताः अत्र सम्मेलनेन किं वा जायेत अमितस्य पिता दृश्येत चेत् वरं खलु यस्य अपघातः जातः तं वयं पश्यामः तस्य पितुः अपघातः सामान्यः न तस्य एक्सीडेंट पितुः एक्सीडेंट सामान्यः न सः वाहनचालकः लोकयानचालकः पिता अमितस्य पिता इदानीं तस्यैव लोकयानचालनसमये एक्सिडेंट अभवत् लोकयानचालक
लोकयानचालकः बस् ड्रैवर् तस्य पितुः अपघातः सामान्यः न वैद्यानाम् अभिप्रायः श्रूयते यत् तस्य पादौ निश्चलौ जातौ स्तः पादौ द्विवचनं इति सर्वं पादौ निश्चलौ जातौ स्तः अतः कदाचित् पादौ कत्येयातां द्विवचनं तस्य कर्तनम् आवश्यकं भवितुम् अर्हति पादद्वयोः कर्तनं यदि तस्य पादौ कत्येयातां तर्हि लोकयानं तेन कथं चाल्येत सः तु चालकः लोकयानचालकः अतः इदानीं पादद्वयं नास्ति चेत् कथं लोकयानचालनं तु नैव शक्येत सर्वकारेण अमितस्य अग्रजा लिपिकापदे नियोज्येत अमितस्य अग्रजा चालकस्य पुत्री चालकपदे कदाचित् अमितः एव नियोजयितुं शक्येत सः एव चालकः भवितुम् अर्हति पुत्रः अत्र अन्य एकः विषयः अस्ति तदर्थम् अमितस्य अपेक्षितेन वयसा भूयेत खलु सः इदानीं मैनर् सः वाहनलोकयानचालकः भवितुम् अर्हति अतः वयसा भूयेत खलु तावता तस्य अम्बया उद्योग अङ्गीक्रियेत अस्तु एषः तु इदानीं युवकः अपि नास्ति विद्यालये पठति पुत्रः अनन्तरं पत्नी अस्ति किल पत्न्याः कृते किमपि उद्योगं दद्यात् सर्वकारेण सा अङ्गीक्रियेत अथवा तावत्पर्यन्तम् उद्योगः रक्षणीयः इति सर्वकाराय तया प्रार्थनापत्रं दीयेत अहम् अत्र आगन्तुं न शक्नोमि उद्योगं प्राप्तुं मम पुत्रः यदा युवकः भवति तदा तस्य कृते किमपि उद्योगं ददातु तावत्पर्यन्तम् उद्योगस्य रक्षणं भवतु इति सा पत्रं दीयेत तया दीयेत तावत्पर्यन्तम् एतस्य गृहसदस्यैः कष्टानि अपि अनुभूयेरन् इदानीं किमपि धनं न मिलति चेत् कष्टं भवति गृहचालनं कथम् अतः अस्माभिः साहाय्यं क्रियेत चेत् तत् कथं यदि अस्माभिः सम्भूय सायं विशेषवर्गाः सञ्चालयेरन् तर्हि 5,000 रूप्यकाणि तु प्राप्येरन् एव वर्गान् चालयामः चेत् धनं मिलति एव आवर्षं वर्गान् सञ्चाल्य अमितस्य मातुः कृते यदि धनं दीयेत तर्हि निश्चयेन तैः कष्टं न अनुभूयेत अस्माभिः निश्चयेन एवं कर्तुं शक्येत अस्तु इदानीं वयं तस्य पितरं द्रष्टुं गच्छामः किं निश्चयेन गच्छामः सर्वे चिकित्सालयं गच्छन्ति अस्मिन् सम्भाषणे स्थूलाक्षरैः मुद्रितानि विधिलिङ्गलकारस्य कर्मणि भावे च रूपाणि सन्ति अत्र भूयेत ज्ञायेत अनन्तरं दृश्येत जायेत कथ्येयाथां चाल्येत शक्येत नियोज्येत अङ्गीक्रियेत अनुभूयेरन् दीयेत अनुभूयेत शक्येत इति विधिलिङ्ग कर्मणि अथवा भावे विधिलिङ्ग रूपाणि सन्ति अत्र पाठे पाठः समाप्तः इदानीं किमपि सन्देहः अस्ति चेत् पृच्छतु वदतु लिपिका पदे नियोज्येत इत्युक्ते किम् रैटर् टैपिस्ट् महोदय आवर्षं वर्गान् सञ्चाल्य इति अत्र अस्ति किल आवर्षम् इत्युक्ते कः अर्थः महोदय पूर्ण 1 फुल् इयर् आवर्षम् अच्छा अस्तु अस्तु महोदय सर्वकारः इत्युक्ते सर्कार गवर्नमेंट वा गवर्नमेंट अन्य
किमपि सन्देहः नास्ति चेत् वयम् इदानीं शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।